हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 31 श्लोका 9. पाशैः बद्धं पाशैः बद्धं पाशैर्बद्धं पाशैर्बद्धं पतगपतिना पतगपतिना दैत्यम् उच्चैः अवादीः दैत्यम् उच्चैः अवादीः. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं तार्क्तीकं दिश मम पदं किं न विश्वेश्वरः असि किं न विश्वेश्वरः असि. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन् पादं मूर्ध्नि प्रणय भगवन् इति अकम्पं वदन्तम् इति अकम्पं वदन्तम् इत्यकम्पं वदन्तम् इत्यकम्पं वदन्तम्. पादं मूर्ध्नि प्रणय भगवन् इत्यकम्पं वदन्तम् पादं मूर्ध्नि प्रणय भगवन् इत्यकम्पं वदन्तम्. प्रह्लादः तं स्वयम् उपगतः प्रह्लादः तं स्वयम् उपगतः प्रह्लादस्तं स्वयमुपगतः प्रह्लादस्तं स्वयमुपगतः. मानयन् अस्तवीत् त्वां मानयन् अस्तवीत् त्वां. प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्ताम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्ताम्. पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्तम्. पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्त्वाम्. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्त्वाम्. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्त्वाम्. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्त्वाम्. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः. तार्क्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्त्वाम्.